नमस्ते प्रिय प्रेक्षकाः समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। इस्रायेल राष्ट्र सन्दर्शनस्य द्वितीये दिने उभयोः राष्ट्रयोः गुणप्रददायिनीं स्वतन्त्रवाणिज्यसमयव्यवस्थां याथात्थे वर्तितुं निर्णयं कृतवान् अस्ति। वाणिज्य कार्षिक ऊर्ज मत्स्यबन्धन डिजिटल रूप्यकाणां क्रयविक्रय सैबर् रङ्गेषु एव सहकारित्वे वर्तितुं हस्ताक्षरम् उभयराष्ट्राभ्यां कृतम् अस्ति। गुरुवारे इस्रायेल प्रधानमन्त्रिणा श्रीमता बेंजामिन नेतन्याहू महोदयेन साकं सञ्जातात् साक्षात्कारात् परमेव ईदृशनिर्णयेषु प्रवेष्टुं धारणा अजायत। सैनिकोपकरणानि संयुक्तरीत्या निर्माय प्रतिरोधमेखलायां कृतायां चर्चायां च निर्देशः स्वीकृतः अस्ति। द्वितीयस्य विश्वमहायुद्धकालस्य द्यूतवंशहत्यायाः स्मारकानि गुरुवारे श्रीनरेन्द्रमोदी महोदयः सन्दृष्टवान् अस्ति। अनुस्मरणभाषणे च स्मारकेषु पुष्पचक्रार्पणं च सः कृतवान् अस्ति। मलबार् मेखलासु वर्तमानानां रेल् यात्रिकाणां कृते आश्वासजनकाः वार्ताः एव आगच्छन्ति। मङ्गलापुरं सेण्ट्रल् रेल् निस्थानात् प्रतिवार एक्स्प्रेस् रेल् याने मार्च् मासस्य प्रथमदिने आरब्धुं रेल् मन्त्रालयः निश्चिकाय। तद्दिने प्रधानमन्त्री श्रीनरेन्द्रमोदी महोदयः तमिळ्नाडुराज्यस्य मधुरादेशात् फ्लाग् आफ् कर्म निर्वक्ष्यति। द्वयोः यानयोः मध्ये एकं मङ्गलापुरं रामेश्वरम् इतरं च मैङ्गलूरु चेन्नै मद्रास् ताम्रं च भवेयुः। एतद्विना केरलदेशात् अधुना यात्रां कुर्वतां 6 स्पेशल् रेल् यानानां स्थिरत्वं दातुमपि रेल्वे संघः निश्चिकाय। केन्द्रमन्त्री श्री जॉर्ज कुर्यं प्रति भारतीय रेल् मन्त्री अश्विनी वैभव एव इत्थं प्रस्तौति स्म। पालक्काड् कण्णूर् कण्णूर् कोळिकोड् तिरुवनन्तपुरं नॉर्थ मैंगलूर अन्त्योदय एक्स्प्रेस् कोल्लम् एर्णाकुलं मेमु प्रभृति 6 रेल् यानानामेव कोल्लम् एर्णाकुलं मेमु एर्णाकुलं वेळाङ्कण्णि विशाखपट्टणं कोल्लं प्रभृति 6 रेल् यानानामेव स्थिरयात्रारूपैः अनुमतिः दत्तवान् अस्ति। धन्यवादः।